अथ षष्ठोऽध्यायः ध्यानम् नागाधीश्वर विष्ठराम् पणिपणोत्तम् सोरुरत्नावली भास्वद्देहलताम् दिवाकरनिभाम् नेत्रत्रयोद्भासिताम् मालाकुम्भकपालनीरजकराम् चन्द्रार्धचूडाम् पराम् सर्वज्ञेश्वर भैरवाङ्कनिलयाम् पद्मावतीम् चिन्तये ॐ ऋषिरुवाच इत्याकर्ण्यवचो देव्या सदूतो मर्षपूरितः समाचष्ट समागम्य दैत्यराजाय विस्तरात् तस्य दूतस्य तद्वाक्यम् आकर्ण्यासुररात्ततः सक्रोधप्राकदैत्यानामधिपम् धूम्रलोचनम् हे धूम्रलोचनाशु त्वम् स्वसैन्यपरिवारितः तामानय बलाद्दुष्टाम् केशाकर्षन विह्वलाम् तत्परित्राणदः कश्चिद्यदि वोत्तिष्ठते परः सहन्तव्योमरो वापि यक्षो गन्धर्व एव वा ऋषिरुवाच तेनाज्ञप्तस्ततः शीघ्रम् स दैत्यो धूम्रलोचनः वृतषष्ट्या सहस्राणामसुराणाम् द्रुतम् ययौ स दृष्ट्वा ताम् ततो देवीम् तु हि नाचल संस्थिताम् जगादोच्चैः प्रयाहीति मूलम् शुम्भनिशुम्भयोः न चेत् प्रीत्याद्य भवति मद्भर्तारमुपैष्यति ततो बलान्नयाम्येष केशाकर्षण विह्वला देव्युवाच दैत्येश्वरेण प्रहितो बलवान् बलसंवृतः बलान्नयसि मामेवम् ततः किम् ते करोम्यहम् ऋषिरुवाच इत्युक्तः सोऽभ्यधावत्तामसुरो धूम्रलोचनः हुङ्कारेणैव तम् भस्म सा चकाराम्बिका ततः अथ क्रुद्धम् महासैन्यमसुराणाम् तथाम्बिका ववर्षसायकैस्तीक्ष्णैस्तथा शक्तिपरश्वधैः ततो हृदसटः कोपात् कृत्वा नादम् सुभैरवम् पपातासुरसेनायाम् सिंहो देव्या स्ववागणः कांश्चित्करप्रहारेण दैत्यानास्येन चापरान् आक्रम्य चाधरेणान्यान् स जघान महासुरान् केषाञ्चित् पाटयामास नखैः कोष्ठानि केसरी तथा तलप्रहारेण शिरांसि कृतवान् पृथक् विच्छिन्नबाहुशिरसः कृतास्तेन तथा परे पपौ च रुधिरम् कोष्ठादन्येषाम् धृतकेसरः क्षणेन तद्बलम् सर्वम् क्षयम् नीतम् महात्मना तेन केसरिणा देव्या वाहनेनातिकोऽपि न श्रुत्वा तमसुरम् देव्या निहतम् धूम्रलोचनम् बलम् च क्षयितम् कृत्स्नम् देवी केसरिणा ततः चुकोपदैत्याधिपतिः शुम्भः प्रस्फुरिताधरः आज्ञापयामास च तौ चण्डमुण्डौ महासुरौ हे चण्ड हे मुण्ड बलैर्बहुभिः परिवारितौ तत्र गच्छत गत्वा च सा समानीयताम् लघु केशेष्वाकृष्य बद्ध्वा वा यदि वः संशयो युधि तदा शेषायुधैः सर्वैरसुरैर्विनिहन्यता तस्याम् हतायाम् दुष्टायाम् सिंहे च विनिपातिते शीघ्रमागम्यताम् बद्ध्वा गृहीत्वा तामथाम्बिका ॐ
इति श्री मार्कण्डेय पुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये शुम्भनि शुम्भसेनानि धूम्रलोचन वधो नाम षष्ठोऽध्यायः। अथ सप्तमोऽध्यायः ध्यानम्। ध्यायेयं रत्नपीठे शुककलपटितं शृण्वतीं श्यामलाङ्गीं न्यस्तैकाङ्घ्रिं सरोजे शशिशकलधरां वल्लकीं वादयन्तीं कल्हाराबद्धमालां नियमितविलसच्चोलिकां रक्तवस्त्रां मातङ्गीं शङ्खपात्रां मधुरमधुमदां चित्रकोद्भासि बालाम्। ॐ ऋषिरुवाच आज्ञप्तास्ते ततो दैत्याश्चण्डमुण्डपुरोगमाः चतुरङ्गबलोपेतायुरभ्युद्यतायुधाः ददृशुस्ते ततो देवीमीषद्धासां व्यवस्थिताम् सिंहस्योपरि शैलेन्द्रशृङ्गे महति काञ्चने ते दृष्ट्वा तां समादातुम् उद्यमं चक्रुरुद्यताः आकृष्टचापासिधरास्तथान्येतत्समीपगाः ततः कोपं चकारोच्चैरम्बिका तानरीन् प्रति कोपेन चास्या वदनमशीवर्णमभूत्तदा भ्रुकुटीकुटिलात्तस्या ललाटफलकाद्रुतम् कालीकरालवदना विनिष्क्रान्तासि पाशिनी विचित्रकड्वाङ्गधरा नरमाला विभूषणा द्वीपि चर्म परीदाना शुष्कमांसाति भैरवा अतिविस्तारवदना जिह्वालनभीषणा निमग्ना रक्तनयना नादा पूरितदिङ्मुखा सा वेगेनाभिपतिता घातयन्ती महासुरान् सैन्ये तत्र सुरारीणामभक्षयत तद्बलम् पाष्णिग्राहाङ्गुशग्राही योधगण्ढा समन्वितान् समादायैकहस्तेन मुखे चिक्षेपवारणान् तथैव योधं तुरगैरथं सारथिना सह निक्षिप्य वक्त्रे दशणैश्चर्वयन्त्यतिभैरवम् एकं जग्राहकेशेषु ग्रीवायामथ चापरम् पादेनाक्रम्य चैवान्यमुरसान्यमपोथयत् तैर्मुक्तानि च शस्त्राणि महास्त्राणि तथा सुरैः मुखेन जग्राहरुषा दशनैर्मथितान्यपि बलिनां तद्बलं सर्वमसुराणां दुरात्मनाम् ममर्दा भक्षयच्चान्यानन्यांश्चाताडयत्तथा असिना निहता केचित् केचित् कड्वाङ्गताडिताः जग्मुर्विनाशमसुरा दण्डाग्राभिहतास्तथा क्षणेन तद्बलं सर्वमसुराणां निपातितम् दृष्ट्वा चण्डोऽभिदुद्रवतां कालीमतिभीषणाम् शरवर्षैर्महाभीमैर्भीमाक्षीं तां महासुरः चातयामास चक्रैश्च मुण्डः क्षिप्तैः सहस्रशः तानि चक्राण्यनेकानि विषमानानि तन्मुखम् बहुर्यथार्कबिम्बानि सुबहूनि घनोदरम् ततो जहासातिरुषा भीमं भैरवनादिनी कालीकरालवक्त्रान्तर्दुर्दर्शदशनोज्ज्वला उत्साय च महासिंहं देवी चण्डमदावता गृहीत्वा चास्य केशेषो शिरस्तेनासिनाच्छिनत् अथ मुण्डोऽभ्यधावत्तां दृष्ट्वा चण्डं निपातितम् तमप्यपातयद्भौमो सा खड्गाभिहतं मृषा
हतशेषं ततः सैन्यं दृष्ट्वा चण्डं निपातितम् मुण्डं च सुमहावीर्यं दिशो भेजे भयातुरम् शिरश्चण्डस्य काले च गृहीत्वा मुण्डमेव च प्राह प्रचण्डाट्टगासमिश्रमभ्येत्य चण्डिका मया तवात्रोपहृतौ चण्डमुण्डौ महापशु युद्धयज्ञे स्वयं शुम्भं निशुम्भं च हनिष्यसि ऋषिरुवाच तावानीतौ ततो दृष्ट्वा चण्डमुण्डौ महासुरौ उवाच कालीं कल्याणी ललितं चण्डिकावचः यस्माच्चण्डं च मुण्डं च गृहीत्वा त्वमुपागता चामुण्डेति ततो लोके ख्याता देवि भविष्यसि ॐ इति श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवीमाहात्म्ये चण्डमुण्डवधो नाम सप्तमोऽध्यायः। अथ अष्टमोऽध्यायः ध्यानम् अरुणां करुणातरङ्गिताक्षीं धृतपाशाङ्कुशबाणचापहस्ताम् अणिमादिभिरावृतां मयूखैः अहमित्येव विभावये भवानीम्। ॐ ऋषिरुवाच चण्डे च निहते दैत्ये मुण्डे च विनिपातिते बहुलेषु च सैन्येषु क्षयितेष्वसुरेश्वरः ततः कोपपराधीनचेता शुम्भप्रतापवान् उद्योगं सर्वसैन्यानां दैत्यानामादिदेशः अद्य सर्वबलैर्दैत्या षटशीतिरुदायुधाः कम्बूनां चतुरशीतिर्निर्यान्त स्वबलैर्वृताः कोटिवीर्याणि पञ्चाशदसुराणां कुलानि वै शतं कुलानि धौम्राणां निर्गच्छन्तु ममाज्ञया कालकादौर्हृदा मौर्या कालकेयास्तथा सुराः युद्धाय सज्जा निर्यान्तो आज्ञया त्वरिता मम इत्याज्ञाप्यासुरपतिः शुम्भो भैरवशासनः निर्जगाम महासैन्यसहस्रैर्बहुभिर्वृतः आयान्तं चण्डिका दृष्ट्वा तत्सैन्यमतिभीषणम् ज्यास्वनैः पूरयामास धरणी गगनान्तरम् ततः सिंहो महानादमतीव कृतवान् नृप घण्डास्वनेन तन्नादमम्बिका चोपबृंहयते धनुर्ज्या सिंहगण्डानां नादापूरितदिङ्मुखा निनादैर्भीषणैः काली जिज्ञे विस्तारिता नना तं निनादमुपश्रुत्य दैत्यसैन्यैश्चतुर्दिशम् देवी सिंहस्तथा काली सरोषैः परिवारिताः एतस्मिन्नन्तरे भूप विनाशाय सुरद्विषा भवायामरसिंहानामतिवीर्यबलान्विताः ब्रह्मेश गुहविष्णूनां तथेन्द्रस्य च शक्तयः शरीरेभ्यो विनिष्क्रम्य तद्रूपैश्चण्डिकाम्ययुः यस्य देवस्य यद्रूपं यथा भूषणवाहनम् तद्वदेव हि तच्छक्तिरसुरान्योद्धुमाययौ हंसयुक्तविमानाग्रे साक्षसूत्रकमण्डलुः आयाता ब्रह्मणः शक्तिर्ब्रह्माणि सा विधीयते मागेश्वरी वृषारूढा त्रिशूलवरधारिणी महागिवलया प्राप्ता चन्द्ररेखा विभूषणा कौमारी शक्तिगस्ता च मयूरवरवाहना
योद्धुमव्याययौ दैत्यानम्बिका गुहरूपिणी तथैव वैष्णवे शक्तिर्गरुडोपरि संस्थिता शङ्खचक्रगदा शार्ङ्गखड्गहस्ताभ्युपाययौ यज्ञवाराहमतुलम् रूपम् या बिभ्रतो हरेः शक्तिः साप्याययौ तत्र वाराहीम् बिभ्रति तनुम् नारसिंहे नृसिंहस्य बिभ्रति सदृशम् वपुः प्राप्ता तत्र सटाक्षेप क्षिप्र नक्षत्र संगतिः वज्रहस्ता तथैवैन्द्री गजराजो परिस्थिता प्राप्ता सहस्रनयना यथा शक्रस्तथैव सा ततः परिवृतस्ताभिरीशा नो देवशक्तिभिः हण्यन्तामसुरा शीघ्रम् मम प्रीत्याह चण्डिका ततो देवी शरीरात्तो विनिष्क्रान्तातिभीषणा चण्डिका शक्तिरत्युग्रा शिवा शतनिनादिनी सा चागधूम्रजटिलमीषा नम पराजिता दूतत्वम् गच्छ भगवन् पार्श्वम् शुम्भनिशुम्भयोः ब्रूहि शुम्भम् निशुम्भम् च दानवावति गर्वितौ ये चान्ये दानवास्तत्र युद्धाय समुपस्थिताः त्रैलोक्यमिन्द्रो लभताम् देवाः सन्तः विर्भुजः योऽयम् प्रयात पातालम् यदि जीवितुमिच्छथ बलाबले पातत चेद्भवन्तो युद्धकाङ्क्षिणः तदा गच्छत तृप्यन्तो मच्छिवाः पिशिते नवः यतो नियुक्तो दौत्येन तया देव्या शिवः स्वयम् शिवदूतीति लोकेऽस्मिन् ततः साख्यातिमागता तेऽपि श्रुत्वा वचो देव्या सर्वाख्यातम् महासुराः अमर्षा पूरिता जग्मुर्यत्र कात्यायनी स्थिता ततः प्रथममेवाग्रे शरशकृष्टिवृष्टिभिः ववर्षरुद्धतामर्षास्ताम् देवी ममरारयः सा च तान् प्रहितान् बाणान् शूलशक्तिपरश्वधान् चिच्छेदलीलयाद्मातधनुर्मुक्तैर्महेशुभिः तस्याग्रतस्तथा काली शूलपातविदारितान् खड्वाङ्गपोथितांश्चारीन् कुर्वती व्यचरत्तदा कमण्डलुजलाक्षेप हतवीर्यान् हतौजसः ब्रह्माणि चाकरोच्छत्रोन्येन येन स्म धावति माहेश्वरी त्रिशूलेन तथा चक्रेण वैष्णवी दैत्यान्दघानकौमारी तथा शक्त्यातिकोपना ऐन्द्रीकुलिशपातेन शतशो दैत्यदानवाः पेतुर्विदारिताः पृथ्व्याम् मृदिरौघप्रवर्षिणः तुण्डप्रहारविध्वस्ता दंष्ट्राग्रक्षतवक्षसः वाराघमूर्त्या न्यपतन् चक्रेण च विदारिताः नखैर्विदारितांश्चान्यान् भक्षयन्ति महासुरान् नारसिंहे च चाराजौ नादापूर्णदिगम्बरा चण्डाट्टगासैरसुरा शिवदोत्यभिदूषिताः पेतुः पृथिव्याम् पतितांस्ताम् शकादाथ सा तदा इति मातृगणम् क्रुद्धम् मर्दयन्तम् महासुरान् दृष्ट्वाभ्युपायैर्विविधैर्नेषुर्देवारिसैनिकाः पलायनपरान् दृष्ट्वा दैत्यान् मातृगणार्दितान् योद्धुमभ्याययौ क्रुद्धो रक्तबीजो महासुरः रक्तबिन्दुर्यदा भूमोपतत्यस्य शरीरतः समुत्पतति मेदिन्याम् तत्र मानस्तदासुरः युयुधे स गदा पाणिरिन्द्रशक्त्या महासुरः ततश्चैन्द्रे स्ववज्रेण रक्तबीजमताडयते कुलिशेन हतस्याशु बहुशुश्रावशोनितम् समुत्तस्तुस्ततो योधास्तद्रूपास्तत्पराक्रमाः
यावन्तः पतितास्तस्य शरीराद्रक्तबिन्दवः तावन्तः पुरुषा जातास्तद्वीर्यबलविक्रमाः ते चापि युयुधुस्तत्र पुरुषा रक्तसम्भवाः समम् मातृभिरत्युग्रशस्त्रपातातिभीषणम् पुनश्च वज्रपातेन क्षतमस्य शिरो यदा ववागरक्तम् पुरुषास्ततो जाताः सहस्रशः वैष्णवी समरे चैनम् चक्रेणाभिजगानः गदया ताडयामास ऐन्द्री तमसुरेश्वरम् वैष्णवी चक्रभिन्नस्य रुधिरस्रावसम्भवैः सहस्रशो जगद्व्याप्तम् तत्र बाणैर्महासुरैः शक्त्या जघान कौमारी वारागी च तथासिना माहेश्वरी त्रिशूलेन रक्तबीजम् महासुरम् स चापि गदया दैत्यः सर्वा एवाहनत्पृथक् मात्रेः कोपसमाविष्टो रक्तबीजो महासुरः तस्याः तस्य बहुधा शक्तिशूलादिभिर्भुवि पपातयो वै रक्तौघस्तेन संशतशोऽसुराः तैश्चासुरा सृक्सम्भूतैरसुरैः सकलम् जगत् व्याप्तमासीत्ततो देव भयमाजग्मुरुत्तमम् तान् विषण्णान् सुरान् दृष्ट्वा चण्डिका प्रागसत्वरा उवाच कालीम् चामुण्डे विस्तीर्णम् वदनम् कुरु मच्छस्त्रपातसम्भूतान् रक्तबिन्दोन्महासुरान् रक्तबिन्दोः प्रतीच्य त्वम् वक्त्रेणानेन वेगिना भक्षयन्ति चररणे तदुत्पन्नान्महासुरान् एवमेष क्षयम् दैत्यः क्षीणरक्तो गमिष्यति भक्ष्यमानास्त्वया चोग्रा न चोत्पत्स्यन्ति च परे इत्युक्त्वा ताम् ततो देवी शूलेनाभिजघानतम् मुखेन काली जगृहे रक्तबीजस्य शोणितम् ततो सा वाजघानाथ गदया तत्र चण्डिका न चास्या वेदनाम् चक्रे गदापातोऽल्पिकामपि तस्यागतस्य देहात्तु बहु शुश्रावशोणितम् यतस्ततस्तद्वक्त्रेण चामुण्डा सम्प्रतीच्छति मुखे समुद्गता येऽस्य रक्तपातान्महासुराः तांश्च खादाथ चामुण्डा पपौ तस्य च शोणितम् देवी शूलेन वज्रेण बाणैरसिभिरिष्टिभिः जघानरक्तबीजम् तम् चामुण्डापीतशोणितम् सपपातमये पृष्ठे शस्त्रसङ्घसमागतः नीरक्तश्च महीपाल रक्तबीजो महासुरः ततस्ते हर्षमतुलमवापुस्त्रिदशा नृप तेषाम् मातृगणो जातो ननर्ता शृङ्मदोद्धतः ॐ इति श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवीमाहात्म्ये रक्तबीजवधो नामाष्टमोऽध्यायः।